नमस्ते प्रिय प्रेक्षकः। अत्र श्री वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः कर्मसन्न्यासयोगमिति पंचम अध्यायात् समुद्धृतः पञ्चदशतमः श्लोकः अहमत्र पठामि। नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। अथ श्लोकस्य अस्य पदच्छेदः। न आदत्ते कस्यचित् पापं न च एव सुकृतं विभुः अज्ञानेन आवृतं ज्ञानं तेन मुह्यन्ति जन्तवः। अनन्तरम् अन्वयः। विभुः कस्यचित् पापं न आदत्ते सुकृतं च न एव अज्ञानेन ज्ञानम् आवृतं तेन जन्तवः मुह्यन्ति। अन्ते श्लोकस्य सारांशश्च। परमात्मा कस्यचित् पापं न स्वीकरोति पुण्यं च न स्वीकरोति अज्ञानेन ज्ञानम् अनावृतं भवति। अतः एव जन्तवः अज्ञतां प्राप्नुवन्ति च। धन्यवादः।